श्रीमद्भागवत महापुराणम् एकादश स्कन्धः अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच सत्त्वं रजस्तम इति गुणा बुद्धेर्न चात्मनः सत्त्वे नान्यतमौ हन्यात् सत्त्वं सत्त्वेन चैव हि सत्त्वात् धर्मो भवेद्वृद्धात् पुंसो मद्भक्तिलक्षणः सात्विकोपासया सत्त्वं ततो धर्मः प्रवर्तते धर्मो रजस्तमो हन्यात् सत्त्ववृद्धिरनुत्तमः आशु नश्यति तन्मूलो ह्यधर्म उभये हते आगमोपः प्रजादेशत् कालः कर्म च जन्म च ध्यानं मन्त्रोऽथ संस्कारो दशैते गुणहेतवः तत्तत्सात्विकमेवैषां यद्यद्वृद्धा प्रचक्षते निन्दन्ति तामसं तत्तत् राजसं तदुपेक्षितम् सात्विकान्येव सेवेत पुमान् सत्त्वविवृद्धये ततो धर्मस्ततो ज्ञानं यावत् स्मृतिरपोहनम् वेणुसङ्घर्षदो वह्निर्दग्ध्वा शाम्यति तद्वनम् एवं गुणव्यत्ययजो देहः शाम्यति तत्क्रियः। उद्धव उवाच विदन्ति मर्त्याः प्रायेण विषयान् पदमापदाम् तथापि भुञ्जते कृष्ण तत्कथं श्वखराजवत्। श्रीभगवानुवाच अहमित्यन्यथा बुद्धिः प्रमत्तस्य यथा हृदि उत्सर्पति रजो घोरन् ततो वैकारिकं मनः रजो युक्तस्य मनसः संकल्पः सविकल्पकः ततः कामो गुणध्यानात् दुस्सहः स्याद्धि दुर्मतेः करोति कामवशगः कर्माण्यविजितेन्द्रियः दुःखोदर्काणि सम्पश्यन् रजो वेगविमोहितः रजस्तमोभ्यां यदपि विद्वान् विक्षिप्तधीः पुनः अतन्द्रितो मुनो युञ्जन् दोषदृष्टिर्न सज्जते अप्रमत्तो नुयुञ्जीत मनो मय्यर्पयन् शनैः अनिर्विण्णो यथा कालै जितश्वासो जितासनः एतावान् योग आदिष्टो मच्छिष्यैः सनकादिभिः सर्वतो मन आकृष्य मय्यद्धावेश्यते यथा। उद्धव उवाच यथा त्वं सनकादिभ्यो येन रूपेण केशव योगमादिष्टवानेतद् रूपमिच्छामि वेदितुम्। श्रीभगवानुवाच पुत्रा हिरण्यगर्भस्य मानसाः सनकादयः पप्रच्छुः पितरं सूक्ष्माय योगस्यैकान्तिकीं गतिम्। सनकादय ऊचुः गुणेष्वाविशते चेतो गुणाश्चेतसि च प्रभो कथमन्योन्यसन्त्यागो मुमुक्षोरतितितीर्षो। श्रीभगवानुवाच एवं पृष्ठो महादेवः स्वयं भूर्भूतभावनः ध्यायमानः प्रश्नबीजन् नाभ्यपद्यत कर्मभिः स मां चिन्तयद्देवः प्रश्नपारतितीर्षया तस्याहं हंसरूपेण सकाशमगमन्तदा दृष्ट्वा मान्त उपव्रज्य
कृत्वा पादाभिवन्दनं ब्रह्माण्मग्रतः कृत्वा पप्रच्छुक्को भवानिति इत्यहं मुनिभिः पृष्टस्तत्त्वजिज्ञासुभिस्तदा यदवोचमहन्तेभ्यस्तदुद्धव निबोध मे वस्तुनो यद्यनान्नात्वमात्मनः प्रश्न ईदृशः कथं घटेत वो विप्राः वक्तुर्वा मे क आश्रयः पञ्चात्मकेषु भूतेषु समानेषु च वस्तुतः को भवानिति वः प्रश्नो वाचारम्भो ह्यनर्थकः मनसा वचसा दृष्ट्या गृह्यतेऽन्यैरपीन्द्रियैः अहमेवन्न मत्तोऽन्य दिति बुद्ध्यद्वमैजसा गुणेष्वाविशते चेतो गुणाश्चेतसि च प्रजाः जीवस्य देह उभयं गुणाश्चेतो मदात्मनः गुणेषु चाविशच्चित्तमभीक्ष्णं गुणसेवया गुणाश्च चित्तप्रभव मद्रूप उभयं त्यजेत् जाग्रत् स्वप्नः सुषुप्तं च गुणतो बुद्धिवृत्तयः तासां विलक्षणो जीवः साक्षित्वेन विनश्चितः यर्हि संसृतिबन्धोऽयमात्मनो गुणवृत्तिदः मैत्रुर्ये स्थितो जह्यात् त्यागस्तद्गुणचेतसाम् अहङ्कारकृतं बन्धमात्मनोऽर्थविपर्ययम् विद्वान् निर्विद्य संसार चिन्तान्तुर्ये स्थितस्त्यजेत् यावान्नानार्थधीः पुंसो न निवर्तेत युक्तिभिः त्यागर्त्यपि स्वप्ननज्ञः स्वप्ने जागरणं यथा असत्त्वात् मनोऽन्येषां भावानान्तकृताभिधा गतयो हेतवाश्चास्य वृषा स्वप्नदृशो यथा यो जागरे बहिरनुक्षणधर्मिणोऽर्थान् भुङ्क्ते समस्तकरणैरुदितः सदृक्षान् स्वप्नेषु सुप्त उपसंहरते स एकः स्मृत्यन्वयात् त्रिगुणवृत्तिदृगिन्द्रियेशः एवं विमृश्य गुणतो मनसस्त्रवस्था मन्मायया मयि कृता इति निश्चितार्थाः संच्छिद्य हार्दमनुमा न सुदक्ति तीक्ष्णज्ञानासिना भजत माखिल संशयादिम् ईक्षते विभ्रममिदं मनसो विलासन् दृष्ट्वं विनष्टमतिलोलमलातचक्रं विज्ञानमेकमुरुदेव विभाति माया स्वप्नस्त्रिधा गुणविसर्गकृतो विकल्पः दृष्टिं ततः प्रतिनिवर्त्य निवृत्ततृष्णस्तूष्णीं भवेन्निजसुखानुभवो निरीहः सन्दृश्यते क्व च यदीदमवस्तु बुद्ध्या त्यक्तं भ्रमाय न भवेत् स्मृतिरानिपातात् देहं च नश्वरमवस्थितमुत्थितं वा सिद्धो न पश्यति यतोऽध्यगमत्स्वरूपं दैवादपेतमुत दैववशादुपेतं वासो यथा परिकृतं मदिरा मदान्धः देहोऽपि देववशगः खलु कर्म यावत् स्वात्मकं प्रति समीक्षत एव सासु तं सप्रपञ्च
पञ्चमधिरूढसमाधियोगः स्वाप्नं पुनर्न भजते प्रतिबुद्धवस्तुः मयैतदुक्तं वो विप्रः गुह्यं यत् साङ्ख्ययोगयोः जानीतमागतं यज्ञैः युष्मद्धर्मविवक्षया अहं योगस्य साङ्ख्यस्य सत्यस्यर्त्यस्य चेतसः परायणं द्विजश्रेष्ठा श्रियः कीर्तेर्दमस्य च मां भजन्ति गुणाः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियमात्मानं साम्यासङ्गादयो गुणाः इति मे छिन्न संदेहा मुनयः सनकादयः सवाजयित्वा परया भक्त्या गृणतः संस्तवैः तैरहं पूजितः सम्यक् संस्तुतः परमर्षिभिः प्रत्येयाय स्वकन्धाम पश्यतः परमेष्ठिनः